मोदि श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिरऋतो माघमासे कृष्णपक्षे अद्य द्वितीयान्तिथौ वासराद्वासरस्तु भौमवासरे अधिदिवसनक्षत्रे मघानक्षत्रे महानक्षत्रे श्रवणानक्षत्रे मकरस्थिते श्रीसूर्ये सिंहस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानान् सत्सु शोभननामयोगे तैतलनामकरणे एवं गुणविशेषणविशिष्टायां शुभातिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कारसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।